सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। या श्लोकाचा अर्थ आहे, सर्वे भवन्तु सुखिनः, सर्वांच्या आयुष्यामध्ये सुख लाभू दे। सर्वे संतु निरामया, सर्वांचे हृदय निरामय होऊ दे। सर्वे भद्राणि पश्यन्तु मा कश्चित दुःख भाग भवेत। सर्वांच्या आयुष्य रोगमुक्त होऊ दे आणि सर्वांच्या आयुष्यामध्ये सर्व मंगलमय होऊ दे, हीच प्रभूचरणी प्रार्थना।